लक्षकोटिचण्डकीर्णसुप्रचण्ड विलपति। लक्षकोटिचण्डकीर्ण सुप्रचण्ड विलपति। अम्ब चन्द्रवदनबिम्ब दीप्तिमाजिलोपति। सिंहशिखर अचलवासि मूलपीठनायिक धर्मार्थकाममोक्ष कल्पवृक्षरेणुका। आकर्ण अरुणवर्णनेत्रश्रवणीं दिव्यकुण्डले डोलतातिपुष्पहारभारपार दाटले। अष्टदण्डिबाजुबन्दिकङ्कणादिमुद्रिका धर्मार्थकाममोक्ष कल्पवृक्षरेणुका। इन्द्रनीलपद्मरागपाचहीर वेगळापायघोळ भोर बोरमाळचन्द्रहार वेगळ पैञ्जणादिभूषणेचि लोपल्यातिपादुका धर्मार्थ काममोक्षकल्पवृक्षरेणुका। इन्द्रचन्द्रविष्णब्रह्मनारदादिवन्दिति आदि अन्तठावहीन आदिशक्ति भगवती प्रचण्डचण्डमुण्डखण्ड विखण्डकारी अम्बिका धर्मार्थकाममोक्ष कल्पवृक्षरेणुका। पर्वताग्रवासि पक्षि अम्ब अम्ब बोलति विशालशालवृक्ष रानीं भवानि ध्यानि डोलति। अवतारकृत्यसारजडमुडादितारका धर्मार्थकाममोक्ष कल्पवृक्षरेणुका। अनन्तब्रह्माण्डकोटिं पूर्वमुखां भैसली अनन्तगुणानन्तशक्तिविश्वजननि भासली। सव्यभागि दत्तात्रिवामभागि कालिका धर्मार्थ काममोक्षकल्पवृक्षरेणुका। पवित्रमातृक्षेत्रधन्य वासपुण्याश्रमीं अम्बदर्शनासि भक्त अभक्तयेतीम् आश्रमीं। म्हणूनि विष्णुदासनी जलाभ पावलाघुका धर्मार्थकाममोक्ष कल्पवृक्षरेणुकां। नीजलाभपावलाफुका अभक्तयेतीमाश्रमीं म्हणूनि विष्णुदास नीजलाभपावलाफुका धर्मार्थकाममोक्षकल्पवृक्षरेणुका। श्रीरेणुकार्पणमस्तु। सन्मङ्गलानि भवन्तु। सर्वकार्यसिद्धिरस्तु।